नमः सर्वेभ्यः। अस्माकं समासवर्गे भवतां सर्वेषां स्वागतम्। अस्माकं विषयः अस्ति तत्पुरुषसमासः इति। आदौ अष्टाध्यायीं पठामः। अत्र कः पठति? विजयलक्ष्मी भगिनी पठितुम् इच्छति वा? अहं प्रयत्नं करोमि। नमस्कार भगिनी, अहं मेहुला अस्मि। नमस्ते महोदय। पृष्ठसङ्ख्या तत्पुरुषसमास अधिकारः 46तमे पृष्ठे। तत्पुरुषः द्विगुश्च द्वितीया श्रितातीतपतितगतात्यस्त प्राप्तापन्नैः स्वयं तेन हट्वाक्षेपे सामी कालाः अत्यन्तसंयोगे च तृतीया तत्कृतार्थेन गुणवचनेन पूर्वसदृशसमोनार्थकलहनिपुणमिश्रश्लक्ष्णैः कर्तृकरणे कृताबहुलं कृत्यैरधिकार्थवचने अन्नेन व्यञ्जनं भक्ष्येण मिश्रीकरणं चतुर्थी तदर्थार्थबलिहितसुखरक्षितैः पञ्चमी भयेन अपेतापोढमुक्तपतिता पत्रस्थैरल्पशः स्तोकान्तिकदूरार्थकृच्छ्राणिक्तेन सप्तमी शौण्डैः सिद्धशुष्कपक्वबद्धैश्च ध्वांक्षेण बन्धैश्च किम् उक्तवती? सिद्धशुष्कपक्वबन्धैश्च बद्धै इति बन्धैश्च ध्वांक्षेण क्षेपे कृत्यैर्ऋणे संज्ञायां क्तेनाहो रात्रावयवाः तत्र क्षेपे पात्रे समितादयश्च पूर्वकालैक सर्वजरत्पुराणनवकेवलाः समानाधिकरणेन दिक्सङ्ख्ये संज्ञायां तद्धितार्थोत्तरपदसमाहारे च संख्यापूर्वो द्विगुः कुत्सितानि कुत्सनैः पापाणके कुत्सितैः उपमानानि सामान्यवचनैः उपमितं व्याघ्रादिभिः सामान्या प्रयोगे विशेषणं विशेष्येन बहुलं पूर्वापर प्रथम चरम जघन्य समान मध्य मध्यम वीराश्च श्रेण्यादयः कृतादिभिः तेन विशिष्टेनान्नै सन्महत्परमोत्तमोत्कृष्टाः पूज्यमानैः वृन्दारकनागकुञ्जरैः पूज्यमानं कतरकतमौ जातिपरिप्रश्ने किं क्षेपे पोटा युवति स्तोक कतिपय घृष्टि धेनुवशावेहद् वष्कयणी प्रवक्तृ श्रोत्रियाध्यापक धूर्तैर्जातिः प्रशंसावचनैश्च युवा खलति पलित वलिन जरतीभिः कृत्यतुल्याख्या अजात्या वर्णो वर्णेन कुमारः श्रमणादिभिः चतुष्पादो गर्भिण्या मयूरव्यंसकादयश्च। द्वितीयाध्याये द्वितीयः पादः पूर्वापराधरोत्तरम् एकदेशी नैकाधिकरणे अर्धनपुंसकं द्वितीय तृतीय चतुर्थ तुर्याण्यन्यतरस्यां प्राप्तापन्ने च द्वितीयया कालाः परिमाणिना नै ईषद्कृता षष्ठी याजकादिभिश्च न निर्धारणे पूर्णगुणसुहितार्थ सदव्यय
स्तव्य समानाधिकरणेन तेन च पूजायाम् अधिकरणवाचिना च कर्मणि च त्रिजकाभ्यां कर्तरि च नित्यं क्रीडा जीविकयोः कु गतिप्रादयः उपपदमतिं अमैवाव्ययेन तृतीया प्रभृति न्यन्यतरस्याम् तृतीया प्रभृतिन्यन्यतरस्यां त्वाच इति तत्पुरुषसमासः। बहु समीचीनं भगिनि, बहु सम्यक्तया पठितवती। धन्यवादः। अधुना अत्र किं कुर्मः, केवलं पुनः एकवारं केवलं द्वितीया तत्पुरुषसमासस्य विषये एकवारं तावत् पठामः। इत्युक्ते तत्र 5 वा 6 सूत्राणि एकः पठति। वंशी भगिनी पठति वा? तत्पुरुषः इति आरभ्य। आं भगिनि, पठामि। पठतु। कति सूत्राणि पठनीयं मया? पठतु, अहं वदामि तावत् यावत्पर्यन्तम्। तत्पुरुषः द्विगुश्च द्वितीयाश्रितातीतपतितगतात्यस्तप्राप्तापन्नैः स्वयं तेन कट्वाक्षेपे सामी कालाः अत्यन्तसंयोगे च तृतीया। अस्तु तावत्। अस्तु अस्तु। अत्यन्तसंयोगे च इति तावत्पर्यन्तं द्वितीया तत्पुरुषसमासः। इत्युक्ते तत्र द्वितीयाश्रितातीतपतितगतात्यस्तप्राप्तापन्नैः स्वयं तेन खट्वा क्षेपे सामी कालाः अत्यन्तसंयोगे च तावत्पर्यन्तं द्वितीया तत्पुरुषसमासः। यतोहि तदेव वयम् आदौ पठामः। अस्तु, समीचीनम्। इदानीं तत्र तत्पुरुषसमासः इति विषयः आरब्धः गतवर्गे। इदानीं तत्र तत्पुरुषसमासस्य प्रभेदाः के सन्ति इत्यपि अस्माभिः एकवारं ज्ञातम्। इदानीं ततः अग्रे सर्तुं शक्नुमः। तत्पुरुषसमासस्य इदानीं समासस्य प्रक्रिया कथं भवति इति वयं सर्वे सम्यक्तया जानीमः। तत्पुरुषसमासस्य प्रसङ्गे प्रक्रिया कथं भवति, कुत्र भेदः अस्ति इति किञ्चित् तत्र पश्यामः। अत्र पुनस्मरणमेव किञ्चित् नूतनविषयः अपि अस्ति। अतः इदानीं तत्पुरुषसमासस्य विषये 5 उपाङ्गानि इति पश्यामः। ततः आरभ्य अत्र वंशी भगिनी भवतेव पठतु। आं भगिनि, पठामि। एकनिमिषम्। तत्पुरुषसमासस्य विषये 5 उपाङ्गानि पश्यामः। प्रथममस्ति प्रातिपदिकसंज्ञा। समासस्य विधानं भवति केनचित् तत्पुरुषसमास सम्बद्धसूत्रेण। तत्पश्चात् समासस्य प्रातिपदिकसंज्ञा विद्यते कृत्तदितसमासाश्च इति सूत्रेण। प्रातिपदिकसंज्ञानन्तरं पूर्वोत्तरपदयोः विभक्तिप्रत्ययस्य लोपः क्रियते सुपो धातु प्रातिपदिकयोः इति सूत्रेण। यथा अव्ययीभावसमासे अस्माभिः प्रक्रिया अधीता, तथैव तत्पुरुषसमासस्य विषये अपि चिन्तनीयम्। अस्तु, यथा वयम् एतद् वयं जानीमः खलु। अग्रे गच्छतु। पूर्वनिपातः प्रथमानिर्दिष्टं समास उपसर्जनम् इति संज्ञासूत्रेण तत्पुरुषसमासविधायकसूत्रे यत् पदं प्रथमा विभक्तौ निर्दिष्टमस्ति तस्य उपसर्जनसंज्ञा भवति। यस्य पदस्य उपसर्जनसंज्ञा भवति तत् पदं पूर्वं तिष्ठति, उपसर्जनं पूर्वम् इति सूत्रेण। तदपि वयं पठितवन्तः पूर्वनिपातः। तत्पुरुषसमासश्च लिङ्गम्। तत्पुरुषसमासे द्वन्द्वसमासे च उत्तरपदस्य यत् लिङ्गं तदेव लिङ्गं भवति समस्तपदस्य। तदर्थं सूत्रम् अस्ति परवलिङ्गं द्वन्द्वतत्पुरुषयोः इति। अस्तु, तत्र एकं तत्पुरुषस्य यत् समासः अस्ति तस्य लिङ्गं निर्धारणं भवति एतस्य सूत्रस्य कारणेन। परवलिङ्गं द्वन्द्वतत्पुरुषयोः इति सूत्रेण तत्पुरुषसमासस्य अपि च द्वन्द्वसमासस्य द्वयोः उत्तरपदप्राधान्यं भवति। तत्र उत्तरपदप्राधान्येन तत्र यत् लिङ्गं
भवति उत्तरपदे तदेव लिङ्गं भवति समस्तपदस्य अपि इति अवगच्छामि भगिनि। तत्र अव्ययीभावसमासस्य विषये लिङ्गं किमासीत्? अव्ययीभावसमासे चेत् प्रायः पूर्वपदप्राधान्यमस्ति, अतः यत् पूर्वपदे तु अव्ययमस्ति, अतः तस्य अव्ययपदम् इत्युक्ते तत्र लिङ्गस्य विषयः नास्ति, अतः तत्र अव्ययम् इति भवति, अव्ययपदस्य नपुंसकलिङ्गे एव भवति, अतः अन्तिमसमस्तपदम् अपि नपुंसकलिङ्गे एव भवति। सम्यक्। अव्ययीभावसमासस्य प्रसङ्गे समस्तपदं नपुंसकलिङ्गे भवति, अव्ययमपि भवति। सूत्रं किमस्ति? अव्ययीभावश्च इति सूत्रेण अव्ययीभावश्च। सत्यं, समीचीनम्। अव्ययीभावश्च इति सूत्रमस्ति। एकं तु संज्ञासूत्रमस्ति, समानरूपमस्ति, द्वितीयं तु द्वितीयाध्याये अस्ति, एकं तु तत्र द्वितीयसूत्रेण तु लिङ्गनिर्धारणं भवति भगिनि। सत्यं, तत्र सत्यम्। अव्ययीभावश्च इति द्वितीयाध्याये सूत्रमस्ति, तेन लिङ्गनिर्णयः समासः नपुंसकलिङ्गे इति उक्तम्। यत् सूत्रं प्रथमाध्याये अस्ति तेन संज्ञा क्रियते, अव्ययीभावसमासः अव्ययं भवति इति संज्ञा क्रियते। अस्तु, तावदुक्तं, समीचीनम्। अधुना धन्यवादः। अधुना अत्र अरविन्द महोदय पठतु, सूत्रं पठतु। परवलिङ्गद्वन्द्व तत्पुरुषयोः। आं भगिनि। परवलिङ्गं द्वन्द्वतत्पुरुषयोः, द्वन्द्वस्य तत्पुरुषस्य च परस्य यत् लिङ्गं तद् भवति। उत्तरपदलिङ्गं द्वन्द्वपुरुषयोः विधीयते। सा नपुंसकम् इत्यनेन सूत्रेण समाहारद्वन्द्वे नपुंसकलिङ्गस्य विहितत्वात् इतरेतरयोगदन्तस्य क्रियते ग्रहणम् अस्मिन् सूत्रे। द्वन्द्वश्च तत्पुरुषश्च द्वन्द्वतत्पुरुषयोः तयोः द्वन्द्वतत्पुरुषयोः परवत् अव्ययं लिङ्गं प्रथमान्तं द्वन्द्वतत्पुरुषयोः षष्ट्यन्तं त्रिपदमिदं सूत्रम् अनुवृत्तिसहितसूत्रं द्वन्द्वतत्पुरुषयोः परवत् लिङ्गम्। तत्सूत्रं भवति परवत् लिङ्गं भवति द्वन्द्वपुरुषसमासयोः इति अर्थं भवति। परवत् इत्युक्ते उत्तरपदवत् इति भवति। तत्र सा नपुंसकम् इत्यनेन सूत्रेण समाहारद्वन्द्वे नपुंसकलिङ्गस्य विहितत्वात् इतरेतरयोगद्वन्द्वस्य क्रियते ग्रहणम् अस्मिन् सूत्रे। तत् न अवगतं भगिनि। अत्र परवल्लिङ्गं द्वन्द्वतत्पुरुषयोः इत्यस्य परवल्लिङ्गम् इत्यस्य किमस्ति? परवल्लिङ्गं परवत् लिङ्गम्। सूत्रं स्मरति वा? तोर्लि इति सूत्रमस्ति। तोर्लि इति सूत्रेण तत्र तकारस्य लकारः भवति, अतः परवल्लिङ्गम् इति अस्ति। अस्तु, तत्र सूत्रार्थः सनपुंसकं किम् इति अहं वदामि। सूत्रार्थः कः इति वदतु। द्वन्द्व तत्पुरुषसमासयोः परवत् पदवत् लिङ्गं परवत् लिङ्गस्य उत्तरपदस्य यत् लिङ्गं भवति तदेव द्वन्द्वपुरुषसमास समस्तपदस्य लिङ्गं भवति इति एव तत्र सूत्रस्य अर्थः। समीचीनं समीचीनं। तर्हि एकमेव सूत्रमस्ति अत्र द्वन्द्वसमासस्य लिङ्गस्य निर्णयार्थम् अपि च तत्पुरुषस्यापि निर्णयार्थं। द्वन्द्वसमासः इति भिन्नः समासः, एतस्माभिः न पठितं। द्वन्द्वसमासः इति तत्रापि लिङ्गम् उत्तरपदस्य यद् लिङ्गं तदेव लिङ्गं भवति, तत्पुरुषसमासे अपि तदेव भवति। द्वन्द्वसमासस्य प्रसङ्गे अत्र प्रभेदद्वयमस्ति। इत्युक्ते तत्र इतरेतर द्वन्द्वः इति रामश्च लक्ष्मणश्च इति वदामि चेत् रामलक्ष्मणौ इति अस्ति। रामलक्ष्मणौ इति अस्ति। यदि तत्र समाहारार्थे वक्तुम् इच्छामि, तत्र ग्रूप् कर्तुम् इच्छामि चेत् तत्र घटश्च पटश्च अनयोः समाहारः घटपटम् इति अस्ति। तर्हि घटपटः इत्युक्ते अत्र समूहः अस्ति, घटानां पटानां समूहः यत्र अस्ति तत्र घटपटम् इति वदामः। तत्र यत्
अत्र तत्र पश्यामः चेत् परवल्लिङ्गं द्वन्द्वतत्पुरुषयोः इत्यस्य कार्यं नास्ति तत्र। अत्र समाहारार्थे अस्ति इति कृत्वा तत्र नपुंसकलिङ्गे भवति। यत्किमपि समाहारार्थे अस्ति तत्र नपुंसकलिङ्गं लिङ्गे भवति। इत्युक्ते यदा वयं समूहस्य विषये वदामः तदानीं पूर्वपदस्य उत्तरपदस्य लिङ्गं वयं स्वीकर्तुं न शक्नुमः खलु। अतः तत्र सर्वदा नपुंसकलिङ्गे भवति, यतोहि तत्र समूहः अस्ति इति। एवमेव तत्र खलु भगिनि। हा, एकवचने अपि भवति, सत्यम्। एकवचने अपि भवति, नपुंसकलिङ्गे अपि भवति, सत्यम्। अत्र वचनस्य विषयः अस्ति इति कृत्वा तस्य विषये न उक्तं, परन्तु सत्यमेव यत्र समाहारार्थे अस्ति तत्र नपुंसकलिङ्गे एकवचनं भवति इति अत्र उक्तं। तर्हि तत्र परवल्लिङ्गं द्वन्द्वतत्पुरुषयोः इति अनेन तत्र लिङ्गस्य निर्णयः क्रियते। तत्पुरुषसमासे उत्तरपदस्य यद् लिङ्गम् अस्ति तदेव लिङ्गं भवति समस्तपदस्य। यस्य कः अर्थः इति चेत् इदानीम् एकम् उदाहरणं, सीतायाः पतिः यदा वदामि, सीतायाः पतिः, सीतापति इति समस्तपदम् अस्ति, तर्हि तस्य लिङ्गं किम् इति चेत् पतिः इति उत्तरपदम् अस्ति। उत्तरपदस्य लिङ्गम् अस्ति पुल्लिङ्गम्, अतः समस्तपदस्यापि लिङ्गं पुल्लिङ्गं भवति, अतः सीतापतिः इति पुल्लिङ्गे अस्ति। एवमेव द्वन्द्वसमासे अपि भवति। अस्तु, अग्रे उदाहरणानि सन्ति, पठामः। अग्रे उमा भगिनी पठतु। भगिनी, अत्र परवलिङ्गं द्वन्द्वतत्पुरुषयोः एतत् सूत्रं 2426, इट्स् नाट् 246। 2426 अस्ति। अस्तु, अनन्तरम् ईमेल् प्रेषयतु भगिनि। यत्र मुद्रणदोषाः टङ्कणदोषाः सन्ति मह्यम् ईमेल् प्रेषयतु, वर्गे मास्तु। जानामि तत्र टङ्कणसमये दोषाः भवन्ति, अतः मह्यम् ईमेल् द्वारा प्रेषयतु, वर्गे मास्तु। अस्तु, अग्रे उमा भगिनी। अस्ति वा उमा भगिनी? तर्हि गीताञ्जलि भगिनी पठतु। अस्तु अस्तु, पठतु भगिनि, इदानीं पठतु। सीतायाः पतिः सीतापतिः इति षष्ठी तत्पुरुषसमासः। अस्मिन् समासे उत्तरपदम् अस्ति पतिः इति, तस्य लिङ्गम् अस्ति पुल्लिङ्गम्, अतः समस्तपदस्य लिङ्गम् अपि पुल्लिङ्गम् एव भवति। परवल्लिङ्गं द्वन्द्वतत्पुरुषयोः इति सूत्रेण। अनेन कारणेन सीतापतिः इति तत्पुरुषसमासः पुल्लिङ्गे सिद्ध्यति। एवमेव इतरेतरयोः द्वन्द्वसमासे अपि समासस्य लिङ्गम् उत्तरपदम् आश्रित्य भवति। अत्र दृश्यते सीतायाः पतिः इति विग्रहवाक्यं समस्यते चेत् सीतापतिः इति भवति। विग्रहवाक्ये पतिः इति पुल्लिङ्गः उत्तरपदं भवति, तस्मात् सीतापतिः इति समस्तपदमपि पुल्लिङ्गे भवति। तदाविधमेव द्वन्द्वसमासस्य अपि अस्ति। पठतु अग्रे उदाहरणम्। ओके, कुक्कुटश्च मयूरी च कुक्कुटमयूर्यौ उत्तरपदं स्त्रीलिङ्गे इत्यतः समस्तपदमपि स्त्रीलिङ्गे भवति। मयूरी कुक्कुटश्च, मयूरी कुक्कुटौ, उत्तरपदं पुल्लिङ्गे इत्यतः समस्तपदमपि पुल्लिङ्गे भवति। अत्र द्वन्द्वसमासः अपि कुक्कुटश्च मयूरी उदाहरणेन दृश्यते चेत् कुक्कुटमयूर्यौ इति आगच्छति। मयूरी इति स्त्रीलिङ्गम् अस्ति, तथा समस्तपदमपि स्त्रीलिङ्गे भवति। उत्तरपद तथा स्त्रीलिङ्गे अपि भवति। किन्तु मयूरी कुक्कुटश्च, मयूरी च कुक्कुटश्च इति समस्यते चेत् मयूरी कुक्कुटौ, अत्र कुक्कुटौ पुल्लिङ्गपदं, तस्मात् समस्तपदमपि पुल्लिङ्गे अस्ति। समीचीनं भगिनि, समीचीनं। तावदेव अत्र विषयः अस्ति, अन्यत् किमपि नास्ति।
तत्र समस्तपदस्य द्वन्द्वसमासे अपि च तत्पुरुषसमासे लिङ्गनिर्णयः कथं भवति इति तदर्थम् एकमेव सूत्रं परवल्लिङ्गं द्वन्द्वतत्पुरुषयोः इति सूत्रम्। एकवारं वदतु सूत्रम्। परवल्लिङ्गं द्वन्द्वतत्पुरुषयोः स नपुंसकं समाहारद्वन्द्वं नपुंसके एकवचनं। समीचीनं। सनपुंसकम् इत्यनेन तत्र नपुंसकलिङ्गविधानम् एकवचनस्य विषयेण तत्र नास्ति। भगिनी क्षम्यतां, तत्र इतरेतरो योगद्वन्द्वसमासे इत्युक्ते किमर्थं तत्र एतत् लिखितम् इतरेतरयोः किं तत्र एवमेव इतरेतरयोगद्वन्द्वसमासे इत्युक्ते कः समासः अस्ति भगिनि तत्र? द्वन्द्वसमासः खलु। द्वन्द्वः इत्यस्य कः अर्थः? पदार्थद्वयम् अथवा तस्य अधिकपदार्थाः सन्ति, तेषां तत्र समासः भवति। यत्र अत्र द्वन्द्वसमासे पूर्वपदस्य प्राधान्यम् उत्तरपदस्य प्राधान्यम् इति नास्ति, द्वयोः पदयोः प्राधान्यम् अस्ति। यदि अहं वदामि रामलक्ष्मणौ गच्छतः यदा वदामि, कः गच्छति? रामलक्ष्मणौ द्वौ अपि गच्छति खलु, द्वौ अपि गच्छतः खलु। अतः तयोः द्वयोः अपि क्रियया सह अन्वयः अस्ति। अतः समस्तपदे पूर्वपदस्य प्राधान्यं वा उत्तरपदस्य प्राधान्यं वा? द्वयोः प्राधान्यम् अस्ति किल, द्वयोः। यत्र द्वयोः प्राधान्यं भवति तादृशसमासः द्वन्द्वसमासः। द्वन्द्वसमासे प्रभेदद्वयम् अस्ति, समाहारद्वन्द्वः इतरेतरयोगद्वन्द्वः। यत्र समाहारः इति वदामः चेत् समूहरूपेण वयं पश्यामः समस्तपदम्। पटश्च घटश्च इत्यदा वदामः चेत् तत्र समूहः पटाः घटाः, पटाः च घटाः च इति यदा वदामि, घटपटम् इति वदामः चेत् तत्र समूहः अस्ति, बहूनां पदार्थानां समूहः अस्ति। तत्र नपुंसकलिङ्गे भवति समस्तपदम्। यतोहि तत्र पूर्वपदस्य भिन्नलिङ्गं भवितुमर्हति, उत्तरपदस्य भिन्नलिङ्गं भवितुमर्हति। तथापि तत्र उत्तरपदस्य लिङ्गम् इति न वदामः, समूहार्थे अस्ति इति कृत्वा। अस्तु। परन्तु अत्र यदा वयम् इतरेतरयोगद्वन्द्वः इति यदा वदामः, तत्र रामश्च लक्ष्मणश्च यदा वदामः, तत्र उत्तरपदस्य यद् लिङ्गं तदेव भवति समस्तपदस्य लिङ्गम्। अत्र कुक्कुटश्च मयूरी च इत्यत्र समूहः नास्ति, केवलं पदार्थद्वयमेव अस्ति। कुक्कुटः अस्ति, मयूरी अस्ति, द्वयोः इदानीं समासः। तर्हि उत्तरपदस्य लिङ्गं मयूरी इति कृत्वा समस्तपदस्य लिङ्गम् अत्र कुक्कुटमयूर्यौ इति द्विवचने अस्ति। यतोहि पदार्थद्वयम् अस्ति इति कृत्वा द्विवचने। किमर्थं तत्र द्विवचने अस्ति इति चेत् द्वयोः पदयोः अन्वयः भवति खलु क्रियया सह, तदर्थम्। अतः कुक्कुटमयूरी इति नास्ति, परन्तु कुक्कुटमयूर्यौ इति अस्ति द्विवचने। मयूरी इति शब्दस्य प्राधान्यमस्ति, उत्तरपदस्य प्राधान्यमस्ति। न मयूरी इत्यस्य प्राधान्यं नास्ति, द्वयोः प्राधान्यं, क्षम्यतां, द्विवचने अस्ति, क्षम्यतां, द्विवचने द्वयोः प्राधान्यम् अस्ति, परन्तु लिङ्गं तु उत्तरपदस्य लिङ्गम्। भगिनी, यदा तर्हि अत्र कुक्कुट मयूरी इति एव अत्र स्त्रीलिङ्गे अस्ति, अतः एव वयं ज्ञातुं शक्नुमः इतरेतरयोगद्वन्द्वसमासः अस्ति खलु। यदा नपुंसकलिङ्गम् अस्ति चेत् समाहारः द्वन्द्वः अस्ति इति ज्ञातुं शक्नुमः। तथा न वक्तुं शक्यते। यदि अत्र उत्तरपदं नपुंसकलिङ्गे अस्ति चेत् तदा नपुंसकलिङ्गे भवति खलु समासः। तर्हि सन्दर्भं दृष्ट्वा जानीमः वा कथं? सन्दर्भं दृष्ट्वा एव जानीमः, नो चेत् न जानीमः। घटः पटः इति अस्ति चेत् तत्तु नपुंसकलिङ्गे अस्ति चेत् अपि तत्र द्विवचने यदि भवति, नपुंसकलिङ्गे द्विवचने अस्ति चेत् भिन्नं भवति खलु। समाहारः तु एकवचने भवति, अतः ज्ञातुं शक्नुमः। समाहारे एकवचने, एकवचने द्विवचने इति भेदः। नमस्ते भगिनि, एकः प्रश्नः अस्ति। इदानीं तु वयं रामलक्ष्मणौ इति वदामः, अथवा सीतारामौ वदामः। इदानीं तु परिवर्तनं कर्तुं शक्नुमः किं? सीतारामौ रामसीते भवितुं शक्नोति किम्?
तदर्थं नियमाः सन्ति। द्वन्द्वसमासस्य बहवः नियमाः सन्ति, तान् नियमान् अग्रे पठामः। नियमाः सन्ति, किं पदं पूर्वं स्यात् इति बहवः नियमाः सन्ति। अतः तत्र न वक्तुं शक्नोमि इदानीं किं पदं पूर्वं स्यात् इति। सामान्यतया अस्तु रामः लक्ष्मणः इति चेत् लक्ष्मणः रामः, वयं लक्ष्मणरामौ इति कदापि न शृण्मः। रामलक्ष्मणौ इति एव शृण्मः, इत्युक्ते तदर्थं नियमाः सन्ति। तस्मिन् सन्दर्भे पठामः क्रमेण। बहूनि सूत्राणि सन्ति तत्र, वार्तिकानि सूत्राणि सन्ति। अस्तु, इदानीं भगिनी मम संशयः अस्ति। सीतारामौ इति द्वन्द्वसमासः, सीताराम इति तु पुरुषस्य नाम न, तद् पुल्लिङ्गम् अस्ति, तदपि समस्तपदं वा? तत्तु नाम एव। सीतारामः सीतारामः इति तत्र तु संज्ञापदमस्ति। संज्ञापदं सीतायाः रामः सीतारामः। ओहो, सीतायाः रामः षष्ठी तत्पुरुषः। तथा किमपि वक्तव्यं भवति, संज्ञापदमस्ति खलु। अस्तु अस्तु, सर्वे सीतारामौ द्वन्द्वसमासं भवति चेत् सीतारामौ इति भवति, सत्यं। सीतारामौ, यथा मातापितरौ इति वदति एवमेव सीतारामौ। अत्र द्वन्द्व तत्पुरुषसमासस्य विषये अग्रे पठिष्यामः। अत्र नियमाः सन्ति, अस्माकं मनसि इदानीं तत्पुरुषसमासः इति विषयः, अतः तस्मिन् विषये अवधानं। द्वन्द्वसमासस्य विषये लिङ्गं कथं भवति तत्सर्वं पुनः विचारः भवति अग्रे। अतः इदानीं तत्र अग्रे पाठं प्रति गच्छामः। अस्माकं सामान्यतत्पुरुषसमासः इति विषयः, अतः तत्र पश्यामः। अस्तु, इदानीं गीताञ्जलि भगिनी पठतु। समासान्तप्रत्ययाः। समासप्रक्रियायां कुत्रचित् समासान्तप्रत्ययः विधीयते इति जानीमः। समासान्ताः समासस्य अवयवाः सन्ति इत्यतः एव समासान्तानां योजनानन्तरं सम्पूर्णस्य समस्तपदस्य प्रातिपदिकसंज्ञा भवति। यद्यपि एतानि कार्याणि समस्तपदस्य निर्माणे भवन्ति, तथापि प्रक्रिया तु तद्धितप्रक्रियाम् आश्रित्य एव भवति। नाम तद्धितप्रकरणे यानि सूत्राणि प्रसक्तानि भवन्ति तद्धितप्रक्रियायां, तानि समासप्रक्रियायाम् अपि प्रसक्तानि भवन्ति, यतोहि समासान्ताः तद्धिताधिकारे सन्ति। अत एव पाणिनिना एते समासान्तप्रत्ययाः तद्धिताधिकारे स्थापिताः। अस्तु, चतुर्थसोपानं तु समासान्त प्रत्यय विधानम् अस्ति। अत्र तत्पुरुष समासे अपि इति दत्तं। समासप्रक्रिया तद्धितप्रक्रियाम् इव भवति, यतोहि सर्वाणि सूत्राणि समानेव सन्ति चेत् तद्धिताधिकारे एव सर्वाणि सूत्राणि सन्ति, अपि च प्रक्रिया अपि समानेव अस्ति इति दत्तं भगिनि। सत्यं, समासान्तप्रत्ययाः तु तद्धित अधिकारे सन्ति। तद्धित अधिकारे सन्ति समासान्तप्रत्ययाः। अस्माभिः अव्ययीभावसमासस्य प्रसङ्गे पठिताः एव तान् प्रत्ययान् अस्माभिः। ते तत्र प्रक्रियावसरे कथं भवति इति अपि वयं ज्ञातवन्तः। तदेव पुनः अत्र उक्तमस्ति, तद्धिताधिकारे एव एते सर्वे समासान्तप्रत्ययाः सन्ति। किमर्थं तद्धिताधिकारे स्थापिताः इति चेत् तत्र तद्धितप्रक्रिया यथा भवति तथा अत्रापि भवतु इति कृत्वा एव तद्धिताधिकारे एतानि सूत्राणि स्थापितानि। तर्हि
तदिद अधिकारे कानिचन विशिष्टसूत्राणि अस्माभिः चर्चितानि खलु यस्येति च नस्तदिते तस्य एव प्रसक्तिः अत्रापि भवति नस्तदिते यस्येति च इति सूत्रद्वयं यद् अस्माभिः पठितं तत्र तस्य एव अत्रापि प्रसक्तिः भवति प्रायेण इति तत्र विषयः अस्ति अपि च तत्र समासान्तप्रत्ययः समासस्य अवयवः भवति समासस्य अवयवः भवति अतः सम्पूर्णस्य समासान्तस्य योजनानन्तरं सम्पूर्णस्य समस्तपदस्य प्रातिपदिकसंज्ञा भवति इति अत्र विषयः अस्ति अग्रे तद्धिताः इति विषयः पठतु तद्धिताः चतुर्थ अध्याय प्रथमभाग 670तमं सूत्रम् अधिकारसूत्रम् इदम् अस्य सूत्रस्य अधिकारः अस्ति चतुर्थ अध्याये प्रथम पादे 670तमं सूत्रम् इति सूत्रात् आरभ्य पंचम अध्यायस्य अन्तपर्यन्तं नाम पंचम अध्याये चतुर्थ भागे सप्तत्यधिकशतं सूत्रपर्यन्तम् अस्मिन् अधिकारे ये प्रत्ययाः विधीयन्ते ते सर्वे तद्धितसंज्ञकाः भवन्ति सूत्रं स्वयं सम्पूर्णम् अत्र यथा वयं पूर्वस्मिन् परिच्छेदे पठितं तद्धित सर्वाणि सोपानानि तद्धिताधिकारे एव भवन्ति चेत् एकं सूत्रं तद्धिताः इति मुख्यसूत्रमस्ति अधिकारसूत्रम् इति सूत्रस्य अधिकारः चतुर्थ अध्याये प्रथमभागे 70तमं सूत्रात् पंचम अध्याये चतुर्थ भागे 70+100 सूत्रं पर्यन्तम् अस्ति इति दत्तं भगिनि समीचीनं तद्धिताः इति सूत्रमपि अस्माभिः पूर्वं पठितं तद्धिताः इति अधिकारसूत्रमस्ति तद्धितस्य अधिकारे बहूनि सूत्राणि सन्ति तद्धिताः इति अधिकारसूत्रमस्ति तत्र विधीयमानाः प्रत्ययाः ये सन्ति तेषां तद्धितसंज्ञा भवति तावदेव तत्र अस्तु समासान्तः इति अग्रे मेहुल् महोदय पठति वा आं भगिनि श्रूयते खलु समासान्ताः एतत् अधिकारसूत्रमस्ति अस्मात् सूत्रात् आरभ्य पञ्चमाध्यायस्य अन्तपर्यन्तं ये तद्धितप्रत्ययाः पाठिताः ते समासप्रक्रियायां विधीयन्ते अर्थात् समासान्तस्य अधिकारः पञ्चमे अध्याये चतुर्थपादे 68तमं सूत्रम् इत्यस्मात् सूत्रात् आरभ्य पंचमे अध्याये चतुर्थपादे 60+100 इति सूत्रपर्यन्तम् एते समासान्तप्रत्ययाः प्रातिपदिकात् विधीयन्ते यतोहि न्याप्रातिपदिकात् इति सूत्रस्य अधिकारः अस्ति चतुर्थाध्यायात् आरभ्य पञ्चमाध्यायस्य अन्तपर्यन्तम् अस्तु अत्र यथा तद्धिताः इति अधिकारसूत्रमस्ति तत्र समासान्तः इति अपि एकम् अधिकारसूत्रमस्ति एतस्य सूत्रस्य अधिकारः पञ्चमाध्याये चतुर्थपादे 68तम सूत्रात् आरभ्य तदेव तस्य सूत्रसङ्ख्या अस्ति तस्मात् आरभ्य पञ्चमाध्यायस्य अन्तपर्यन्तं विधीयते तर्हि तत्र ते सर्वे प्रत्ययाः तद्धितप्रत्ययाः अपि सन्ति ते पुनः एतेन सूत्रेण अधिकारसूत्रेण समासप्रक्रियायाम् अपि विधीयन्ते अतः तस्य समासान्तः इत्यस्य अधिकारः वयं जानीमः पञ्चमाध्यायस्य अन्तिमसूत्रपर्यन्तं भवति पुनः समासान्तप्रत्ययाः प्रातिपदिकात् विधीयन्ते यतोहि तत्र न्याप्रातिपदिकात् इति पुनः एकम् अधिकारसूत्रमस्ति तस्मिन् अधिकारे सन्ति न्याप्रातिपदिकात् इति सूत्रस्य अधिकारः चतुर्थाध्यायात् आरभ्य पञ्चमाध्यायस्य अन्तपर्यन्तम् अस्ति अतः समासान्तप्रत्ययाः
तद्धितप्रत्ययाः ये सन्ति तस्मिन् ते सर्वे समासप्रक्रियां विधीयन्ते, पुनः ते सर्वे प्रातिपदिकात् विधीयन्ते इति आगच्छति। समीचीनं समीचीनं। तावदेव, अत्र नूतनं किमपि नास्ति। अधिकारसूत्रमस्ति। पश्यामः चेत् समासान्तः इति अधिकारः तद्धित अधिकारे अस्ति, अतः एव समासान्तप्रत्ययानां तद्धितसंज्ञा अपि भवति। अपि च एते सर्वे प्रातिपदिकात् एव विधीयन्ते इति तावदेव। एतेषां विधानानन्तरं सम्पूर्णस्य प्रातिपदिकसंज्ञा इति सर्वं जानीमः। अत्र तत्पुरुषसमासस्य प्रसङ्गे बहूनि सूत्राणि सन्ति। अत्र एकं वक्तुम् इच्छामि, अत्र मम प्रार्थना अस्ति, केवलम् एतेषां सूत्राणाम् एकवारमेव पठामः, विवरणं न वदामः। किमर्थमिति चेत् तत्र प्रक्रिया यदा भवति तदानीं पश्यामः चेदेव इतोपि तत्र किं स्पष्टता भवति, अवगमनं भवति। अतः इदानीं परिचयरूपेण एकवारं किम् अस्ति इति पठामः, परिचयः एव। अतः किमर्थम् इदं, किमर्थं तद् इति तादृशचिन्तनं न कुर्मः। किमर्थम् इति चेत् तस्य प्रयोजनं नास्ति। यदा प्रक्रिया अस्ति तदानीं पश्यामः चेत् स्पष्टता भवति। अतः केवलं परिचयार्थम् एकवारं पठामः। अस्तु महोदय, पठतु तत्र सूत्राणि। अग्रे अस्ति, अग्रे सूत्राणि सन्ति, तत् क्रमेण, नो चेत् एकवारं सूत्राणि कानि इति एकवारं पठतु। बहूनि सूत्राणि सन्ति अत्र, एकवारं पठतु। अस्तु अस्तु, सूत्रक्रमाङ्कः पठामः वा? तत् पठतु एकवारम्। अस्तु, सूत्रक्रमाङ्कः पञ्चमाध्याये सर्वे पञ्चमाध्याये चतुर्थपादे एव सन्ति। अष्टषष्टितमं सूत्रमस्ति समासान्ताः, समासान्तप्रत्ययः इति समासान्त अधिकारसूत्रमस्ति। द्वितीयं षडशीतितमं सूत्रं तत्पुरुषस्याङ्गुलेः संख्याव्ययादेः समासान्तप्रत्ययः अस्ति अच्, समासप्रकारः अस्ति तत्पुरुषसमासान्तप्रत्ययः। अस्तु, अग्रिममस्ति सप्तशीतितमम् अहस्सर्वैकदेशसङ्ख्यातपुण्याच्च रात्रेः, पुनः अच् इति समासान्तप्रत्ययः, तत्पुरुषसमासान्तप्रत्ययः। अग्रिममस्ति अष्टाशीतितमम् अह्नो न एतेभ्यः, प्रकृत्यादेशः इति समासान्तप्रत्ययः। अग्रिममस्ति नवाशीतितमं प्रकृत्यादेशः इत्युक्ते तत्र समासान्तप्रत्ययः नास्ति, परन्तु तत्र तत्पुरुषसमासप्रसङ्गे कस्यचित् पदस्य स्थाने अन्यत् किमपि आदेशः इति अस्ति, तदेव प्रकृत्यादेशः। अस्तु अस्तु, सम्यक्। अग्रिममस्ति नवाशीतितमं न संख्यादेः समाहारे, तत्र प्रकृत्यादेशनिषेधः भवति तेन सूत्रेण। पुनः नवतितमं सूत्रमस्ति उत्तमैकाभ्यां च, तदपि प्रकृत्यादेशनिषेधः करोति। एकनवतितममस्ति राजाहस्सखिभ्यश्टच्, तेन टच् प्रत्ययः विधीयते। द्विनवतितमं सूत्रमस्ति गोरतद्धितलुकि, तेनापि टच् प्रत्ययः विधीयते। त्रिनवतितमं सूत्रमस्ति अग्राख्यायामुरसः, पुनः टच् प्रत्ययः विधीयते। चतुर्नवतितमम् अस्ति अनोष्मायसरसां जातिसंज्ञयोः, तदपि तेनापि टच् प्रत्ययः विधीयते। पञ्चनवतितमस्ति ग्रामकौटाभ्यां च तक्ष्णः, पुनः टच् प्रत्ययः विधीयते। षड्नवतितमम् अस्ति अतेः शुनः, टच् प्रत्ययः विधीयते। सप्तनवतितमम् अस्ति उपमानादप्राणिषु, तो पुनः टच् प्रत्ययः विधीयते। अष्टनवतितमस्ति उत्तरमृगपूर्वाच्च सक्थनः, टच् प्रत्ययः विधीयते। नवनवतितमस्ति नावोद्विगोः, तदपि टच् प्रत्ययः विधीयते तेनापि। शततममस्ति अर्धाच्च, एकशततमस्ति खार्याः प्राचाम्, एते सर्वाणि सूत्रैः टच् प्रत्ययः एव विधीयन्ते। द्विशततमस्ति द्वित्रिभ्यामञ्जलेः। त्रिशततमस्ति अनसन्तान्नपुंसकाच्छन्दसि। चतुर्शततमस्ति ब्रह्मणो जानपदाख्यायाम्। अन्तिमं पञ्चशततममस्ति कुमहद्भ्याम् अन्यतरस्याम्, तेनापि टच् प्रत्ययः विधीयते। ते सर्वे तानि सर्वाणि सूत्राणि तत्पुरुषसमासान्तप्रत्ययानां कृते सन्ति। अत्र बहूनि सूत्राणि सन्ति, परन्तु पश्यन्ति चेत् सर्वत्र टच् विधानमेव, प्रायेण टच् विधानं।
केवलं तत्र एकः प्रकृति आदेशः अपि च स्थलद्वये प्रकृति आदेशस्य निषेधः अन्यत्र सर्वत्र पश्यामः चेत् प्रायेण टच् प्रत्ययः भवति कुत्रचित् अच् प्रत्ययः भवति तावदेव इत्युक्ते प्रक्रियावस्थायां यदि तत्र वयं न जानीमः तत्र समस्तपदं जानीमः परन्तु तत्र किं कथं रूपं प्राप्तम् इति न जानीमः चेत् वयम् ऊहां कर्तुं शक्नुमः अत्र टच् प्रत्ययः अस्ति प्रायः अस्ति अतः एवम् अस्ति इति विचिन्त्य पुनः तत्र रिवर्स् इंजिनियरिंग कर्तुं शक्नुमः अत्र कुत्र अस्ति सूत्रम् इति अन्वेष्टुं शक्नुमः यतोहि रूपं दृष्ट्वा वयं ज्ञातुं शक्नुमः खलु अत्र कथञ्चित् तत्र यदि ईकारान्तपदम् अस्ति किमपि कथञ्चित् तत्र टच् इति आगत्य तत्र अदन्तं भवति तदानीं वयम् अवगन्तुं शक्नुमः अत्र किमपि परिवर्तनम् अस्ति अतः प्रायेण टच् प्रत्ययः इति अस्ति इति वयम् ऊहां कर्तुं शक्नुमः इदानीं सूत्रस्य विवरणम् एकवारं पठामः तत्र अधिकं चिन्तनं न कुर्मः अस्तु इदानीं तत्र सरला भगिनी पठति वा धन्यवादः भगिनी नमस्ते भगिनी नमस्कारः भगिनी तत्पुरुष समासान्त प्रत्यय संबंध सूत्राणां सारांशः दीयते ए तत्पुरुषस्याङ्गुले संख्याच्यायादेः तत्पुरुष समासे पूर्वपदं संख्यावाचक शब्दः उत अव्ययवाचक शब्दः अस्ति उत्तरपदं च अंगुलिः इति शब्दः विद्यते तस्मात् अच इति समासान्त प्रत्ययः विधीयते यथा द्वे अंगुली प्रमाणम् अस्य द्वय अंगुलम् इति सूत्र अस्ति तत्पुरुषस्य अंगुले संख्या अव्ययादे यदि तत्पुरुष समासे पूर्वपदं संख्यावाचकपदम् अस्ति वा अव्ययपदम् अस्ति अव्ययवाचकपदम् अस्ति या अव्यय भवति या संख्या भवति उत्तरपदम् अंगुली अस्ति सो तत्र अच् प्रत्यय विधीयते यथा द्वे अंगुली द्वे इति भवति संख्यावाचक अंगुली अस्ति उत्तरपद अंगुली इति यत् दत्तमस्ति प्रमाणमस्य भवति द्वय अंगुलम् इति आगच्छति अंगुली इति तद् अकार अच् ते चकार हल्यन्तमेनेन अपगच्छति इति शिष्यते सो अंगुली यथा अंगुली अकार योजनेन तत् यस्येति आगच्छति भगिनी तदनन्तरं अंगुलमिति यस्येति यथा वयम् अव्ययप्रक्रियायां समासे प्रक्रिया दृष्टवन्तः तत्र योजनेन अंगुली यस्येति तस्य टी भागस्य लोपः भवति अंगुल इति भवति द्वय तदनन्तरम् अम्भावः आगच्छति कथं तत्र दृश्यामः नपुंसकलिङ्गम् इति तत्र द्वि अंगुलम् तत्र सन्धि भवति द्वि इति प्रातिपदिकमस्ति द्वे इति चेत् द्वि अंगुलं तत्र यणसन्धि भूत्वा द्वय अंगुलम् इति भवति बहु समीचीनम् अत्र सम्यक् भवती उक्तवती एव सर्वं परन्तु तादृशचिन्तनम् अग्रे भविष्यति अस्तु इदानीम् अग्रे तत्र पद्मा भगिनी पठितुम् इच्छति वा भगिनी अहस्य सर्वैक सत्यं बिन्दु सत्यम् अह सर्वैक देश संख्यात पुण्याश्च रात्रेः तत्पुरुषसमासस्य पूर्वपदम् अहन् सर्व संख्यात् तथा पुण्य एतेषु कश्चन शब्दः एकदेशवाचकः शब्दः संख्यावाचकशब्दः अथवा अव्ययवाचकः शब्दः अस्ति
तथा च उत्तरपदं रात्रि इति शब्दः अस्ति तस्मात् अच् इति समासान्तप्रत्ययः भवति यथा अहश्च रात्रिश्च यतयोः समाहारः अहोरात्रः सर्वरात्रः पुण्यरात्रः पूर्वरात्रः इत्यादीनि उदाहरणानि एतत् सूत्रं वदति तत्पुरुषसमासस्य पूर्वपदं कश्चन पदेः अस्ति चेत् अहन् संख्यात् पुण्या एतेषु पदानि अस्ति चेत् अच् वाचकम् आगच्छति उदाहरणानि दत्तमस्ति अहोरात्रं सर्वरात्रः पुण्यरात्रः पूर्वरात्रः इत्यादीनि उदाहरणानि उत्तरपदम् अत्र रात्रि अस्ति सत्यं भगिनी नवरात्रि तद् पुल्लिङ्ग संख्यावाचकम् अत्र अहोरात्रः सर्वरात्रः ते सर्वे पुल्लिङ्ग किमस्ति विजयलक्ष्मी भगिनी नवरात्रि इति अशुद्धप्रयोगः वा न नवरात्रि नास्ति नवरात्रम् वयं तु नवरात्रि एव वदामः अस्माकं तत्र प्रान्तीयभाषासु तथा परन्तु संस्कृतभाषायां तु नवरात्रम् इत्येव अस्तु अग्रे भगिनी अत्र द्वे अङ्गुली भवति द्वयङ्गुलं तत्र तु अव्ययीभावसमासः किम् न अव्ययीभावसमासः नास्ति तत्पुरुषसमासः एव प्रक्रिया कथम् अस्ति इति अग्रे पश्यामः द्वे अङ्गुली तत्र सन्धिः एव तत् सम्यक् किन्तु तत्र अङ्गुलं भवति नपुंसकलिङ्ग भवति खलु नपुंसक अत्र कथमस्ति इति पश्यामः तदर्थमेव मया उक्तम् अधिकं चिन्तनं न कुर्मः इति यतोहि न एकक्षणं भगिनि एकक्षणम् अत्र सुमन् भगिनी वदतु नवरात्रमपि तथा एव किम् नवरात्रम् इति द्वन्द्वः किमस्ति नवरात्रं समाहारद्वन्द्वः अस्तु इदानीं द्विगु क्षम्यतां द्विगुसमासः अस्ति समाहारद्विगुः अस्तु इदानीं द्वय अङ्गुलं तथा एव नास्ति किम् द्वयङ्गुलम् इति तत्पुरुषसमासः अस्ति अत्र अच् प्रत्ययः भवति किमर्थं तत्र अङ्गुल इति अदन्तं भवति किमर्थम् अम् अस्ति इति सर्वम् अग्रे पश्यामः अस्ति चेत् द्विगु एव इति किमपि नास्ति अपि च पश्यतु अत्र पश्यतु संख्या अस्ति चेत् द्विगुसमासः भवति चेत् द्विगुसमासः अपि तत्पुरुषसमासः इत्यतः अस्माभिः गतवर्गे पठितं खलु द्विगुसमासः अपि तत्पुरुषसमासः अस्ति अतः तत्पुरुषसमासस्य मया गतवर्गे उक्तं तत्र द्विगुसमासस्य तत्पुरुषसंज्ञा किमर्थम् इति उक्तम् इति चेत् तत्पुरुषसमाससम्बद्ध समासान्तप्रत्ययाः ये सन्ति तेषां सर्वेषां प्रसक्तिः द्विगुसमासे अपि भवतु इति कृत्वा एव द्विगुसमासस्य तत्पुरुषसंज्ञा भवति अस्तु क्षम्यतां भगिनी अहं गतसप्ताहे न आगतवती मुद्रणं शृणोमि शृणोतु अस्तु तर्हि इदानीम् अग्रे भगिनी एकः प्रश्नः अस्ति अत्र द्वे अस्ति न भगिनी अत्र यकारः कथम् आगच्छति तत्तु द्वे ते तु द्वयम् अस्ति इति न द्वे इति नास्ति तत्र प्रातिपदिकं किम् अस्ति द्वि अस्ति खलु अतः सन्धिः तावदेव अस्तु तर्हि अग्रे गोमती भगिनी अस्ति वा गतवती वा अस्मि भगिनी पठतु अग्रे पठामि अह्नोह्न एतेभ्यः
यस्मिन् समस्तपदे सर्वशब्दः संख्यातशब्दः एकदेशवाचकशब्दः उत अव्ययवाचकशब्दः पूर्वपदरूपेण विद्यते तथा च अहन् शब्दः उत्तररूपेण विद्यते तस्मात् टच् इति समासान्तप्रत्यये प्राप्ते अहन् शब्दस्य अह्न आदेशः भवति यथा सर्वाह्नः पूर्वाह्नः इति। एतत् सूत्रं समस्तपदं सर्वाण्ः पूर्वाण्ः इति भवति। पूर्वपदं भवति सर्वशब्दः संख्यातशब्दः एकदेशवाचकशब्दः अव्ययवाचकशब्दः इति पूर्वपदरूपेण शब्दाः भवन्ति। अनन्तरम् अहन् इति शब्दः उत्तरपदे भवति चेत् तत्र टच् इति समासान्तप्रत्ययः भवति। समासान्तप्रत्ययः अपि भवति तत्र। वदतु। तत्र अहन् शब्दस्य अह्न इति आदेशः अपि भवति। समीचीनं, सम्यक्। तर्हि इदानीं तदर्थं तत्र वस्तुतः अहन् इति प्रातिपदिकम् अस्ति। तत्र अहन् इति प्रातिपदिकम् अस्ति, तथापि तत्र अन् इति आदेशः भवति, अह्न् इति आदेशः भवति। अस्तु, अग्रे। अत्र तत्र अस्माकं मनसि बहवः प्रश्नाः स्युः, परन्तु तत्र समाधानम् इदानीं नास्ति। अग्रे पश्यामः। यतोहि इदानीम् अस्माभिः तत्पुरुषसमासस्य विषये न पठितं खलु। प्रथमं तत्पुरुषसमासस्य सूत्राणि कानि इति एकवारं पठामः, तदनन्तरं तत्र समासान्तप्रत्ययाः कथं भवन्ति इति पश्यामः। अस्तु, इदानीम् अग्रे सुमन् भगिनी पठति वा? अहं भगिनी प्रयत्नं करोमि। न संख्या देहे समाहारे समाहार द्विगोः विषये अहन् शब्दस्य अहन् इति आदेशः न भवति यथा द्वयोः अह्नोः समाहारः द्वयः इति भवति। इत्युक्ते कुत्रचित् निषेधः अस्ति। तत्र नकारस्य लोपः इति दृश्यते भगिनि। अहन् अस्ति खलु, तत्र अन्तिमनकारस्य लोपः इति दृश्यते। अहः एव तिष्ठति। इदानीं तु द्वि अधिक अह भवति चेत् द्वयः भवति। समीचीनम्। अस्तु, पुष्पा भगिनी अग्रे। अस्तु भगिनि। उत्तमैकाभ्यां च पञ्चमअध्याये चतुर्थपादे नवतितम सूत्रमस्ति। पुण्यशब्दस्य विषये तथा च एकशब्दस्य विषये अहन् शब्दस्य अह्न आदेशः न भवति। पुण्य अस्तु। यथा पुण्याः एकाः एका पुण्य द्वे। उत्तम कथम् आगच्छति भगिनि अत्र? इदानीं मास्तु, अग्रे पश्यामः किमर्थं तद्। पुण्य अथवा च एक अस्ति शब्दस्य विषये अहन् शब्दस्य अह्न आदेशः न भवति। अत्र पुण्याः अत्र आकारः अस्ति, पुण्य अहः। तत्र दीर्घ सवर्णसन्धि आगच्छति। पुण्याः एकाः तत् अस्ति। समीचीनम्। अग्रे सम्यक्। अग्रे विजया भगिनी पठतु।
अस्ति वा भगिनि? आम् राजा सखीभ्यश्च भगिनी एकः प्रश्नः अस्ति भगिनी, क्षम्यताम्। अत्र संख्यादेः न संख्यादेः तत्र द्वे सूचनशब्दः अस्ति न, तद् कथम् इति तत्र तादृशं भवति। यत्र पूर्वपदे अपि आकारः उत्तरपदे अपि आकारः इति अस्ति चेत् लेखनम् अस्ति प्राचीनग्रन्थेषु तथा दृश्यते। अस्तु, मया न दृष्टं तथैव। अस्माकं करपत्रे पूर्वमपि आसीत् एकवारम्। अस्तु, राजा सखीभ्यश्च यस्य तत्पुरुषसमासस्य उत्तरपदरूपेण राजन् अहन् उत सखी एतेषु कश्चन शब्दः विधीयते, तस्मात् टच् इति समासान्तप्रत्ययः भवति। यथा महाराजः इति राजः इति अन्तिमवर्णः अकारः, तत्र राजन् अहन् अनन्तरं सखी एतेषु कश्चन शब्दः विधीयते चेत् तत्र तस्मात् टच् समासान्तप्रत्ययः विधीयते। उदाहरणमस्ति अत्र महाराजः इति। समीचीनं, सम्यक्। तर्हि अग्रे अरविन्द महोदय पठतु। गोः अतत्विदलुकि समासत्पुरुषसमासे गो इति शब्दः उत्तरपदरूपेण विद्यते। तथा च यत्र तद्धितप्रत्ययस्य लुक् न भवति तत्र टच् इति समासान्तप्रत्ययः विधीयते। यदा परमगवः गो शब्दस्य तद्धितप्रत्ययस्य समासान्ते टच् इति भवति उत्तरपदस्य कारणेन इति दत्तमस्ति। उदाहरणमस्ति परमगवः, गव इति उत्तरपदमस्ति, गो इति कारणेन। समीचीनम्। अग्रे शर्मिला भगिनी पठतु। अत्र किमर्थं एतत् पठामः वयं तस्य विवरणं न कुर्मः इति चेत् परिचयः भवतु, किञ्चित् संस्कारः भवतु इति कृत्वा पठामः। अत्र तस्यापि प्रयोजनम् अस्ति। अत्र समयस्य व्यर्थता इति नास्ति। किमर्थमिति चेत् संस्कारः भवति। एतानि सर्वाणि सूत्राणि अत्र सन्ति इति मनसि किमपि आगच्छति खलु संस्कारः, तदर्थम्। बहु सम्यक्। अस्तु, शर्मिला भगिनी। अग्राख्यायामुरसः तत्पुरुषसमासस्य उत्तरपदरूपेण अग्रः अस्मिन् अर्थे उरस् शब्दः विधीयते चेत् तस्मात् टच् इति समासान्तप्रत्ययः भवति। यथा अश्वानाम् उरः अश्वोरसम्। एतत् सूत्रं वदति यदा तत्पुरुषसमासे उत्तरपदे अग्रः इति अर्थेन उरस् शब्दः आगच्छति तदा टच् प्रत्ययः विधीयते। उदाहरणमस्ति अश्वानाम् उरः अश्वोरसम्। अग्रे पठतु। अत्र उरस् इति डस् इट् मीन् चेस्ट्? अग्रः इत्युक्ते फस्ट् हाफ्, अग्रभागः। श्यामस्सरसां जातिसंज्ञयोः यस्य तत्पुरुषसमासस्य उत्तरपदरूपेण अनस् अश्मन् अयस् तथा सरस् एतेषु कश्चन शब्दः विद्यते, तस्मात् जातौ तथा संज्ञायां गम्यमानायां टच् इति समासान्तप्रत्ययः भवति। यथा महान् च असौ अनः च महानसः। पुनः अत्र उत्तरपदरूपेण केचन शब्दाः दीयते। अनस् अश्मन् अयस् सरस् एतेषु कश्चन शब्दः अस्ति चेत् अपि च
जाति अथवा संज्ञा शब्द अस्ति चेत् तत्र अच् समासान्तप्रत्ययः भवति, यथा महान् च असौ अनः च महानसः। अस्तु, समीचीनम्। अग्रे वंशी भगिनी पठतु। आं भगिनि, तत्र अनोष्मा इत्येतत् पठनीयं किल? अभवत्, क्षम्यतां। ग्रामकौटाभ्यां च तक्षणः। तत्र यस्मिन् तत्पुरुषसमासे पूर्वपदं ग्राम तथा कौट एतयोः किञ्चन अस्ति, तथा च उत्तरपदं तक्षण इति शब्दः अस्ति, तस्मात् टच् इति समासान्तप्रत्ययः भवति, यथा ग्रामस्य तक्षः ग्रामतक्षः। अस्तु, तत्र तत्पुरुषसमासे यदि पूर्वपदं ग्राम नो चेत् तथा ग्राम अपि ग्राम तथा कौट नो च भवति वा? तत्र ग्राम तथा कौट, तथा ग्राम नो चेत् कौट इति शब्दः पूर्वपदे अस्ति, तत्र उत्तरपदे तक्षण इति शब्दः, उत्तरपदे यदि तक्षणशब्दः अस्ति तत्र टच् इति समासान्तप्रत्ययः भवति इति एतत् सूत्रस्य विवरणमस्ति। सम्यक् वा? भगिनी, सर्वं कथं ज्ञातव्यम् इति मम प्रश्नः, न जानामि। न, अत्र बहूनि सूत्राणि सन्ति खलु। अत्र केवलं कानिचन सूत्राणि एव अस्माकं कृते प्राधान्यानि इत्युक्ते प्रमुखानि सूत्राणि। तस्य विषये सम्यक्तया अवगमनं भवति चेत् पर्याप्तम्। इत्युक्ते रात्रिशब्दः, राजाशब्दः, सखीशब्दः, अहन् शब्दः, तस्मिन् विषये वयम् अग्रे तत्र एव अवधानं कुर्मः। अन्यानि सूत्राणि यत्र अस्ति तत्र केवलं विशिष्टसूत्रमस्ति, कुत्रचित् विशिष्टपदमस्ति। यत्र श्वन् इति पदमस्ति, तत्र कुत्र पठामः श्वन् इति काव्येषु कुत्रचित् पश्यामः। अतः तस्य विषये अधिकं चिन्तनं नास्ति। यद्यपि अत्र बहूनि सूत्राणि सन्ति, तथापि अस्माकम् अवधानं केवलं केषुचित् सूत्रेषु एव भवति। अतः तत्र भीतिः मास्तु। अत्र किमर्थम् एतत् सर्वं पठामः इति चेत् वयम् अवगच्छामः, ओ एवं कदाचित् कुत्रचित् काव्येषु श्वन् इति पदमस्ति चेत् तत्र श्वन् इति नकारान्तपदमस्ति, तत्र अन्यत् किमपि रूपं दृश्यते, कथम् इति चेत् ओ प्रायः समासान्तप्रत्ययः पश्यामि कुत्रचित् अस्ति वा सूत्रम् इति अन्वेष्टुं शक्नुमः इति अस्माकम् इदानीन्तनकाले तादृशप्रयोजनम्। यतोहि वयं तु सूत्राणि कण्ठस्थी न कृतानि, अतः तत्र सूत्रमस्ति इति ते अस्माकं मनसि न आगच्छति। अतः तत्र रिवर्स् इंजिनियरिंग् एव कर्तव्यम्। अस्तु भगिनि, अग्रे पठामि। अतेः शुनः, अतेशुनः। यस्मिन् तत्पुरुषसमासे पूर्वपदम् अति तथा उत्तरपदं श्वन् इति अस्ति, तस्मात् टच् इति समासान्तप्रत्ययः भवति, यथा अतिक्रान्तः श्वानम्, अतिश्वः, अतिश्वः। अस्तु, तत्र यदि पूर्वपदे अति इति शब्दः अस्ति, अपि च श्वन् इति उत्तरपदे अस्ति, तस्मिन् स्थितौ टच् इति समासान्तप्रत्ययः विद्यते। उदाहरणमस्ति अतिक्रान्तः श्वानम् अतिश्वः इति भवति। अस्तु, श्रूयते वा भगिनि? श्रूयते, समीचीनं भगिनि। अस्तु, तावदेव। उपमानाद प्राणिषु। उपमानवाची प्रयुक्तः श्वन् शब्दः यस्य तत्पुरुषसमासस्य उत्तरपदरूपेण प्रयुज्यते, तस्मात् टच् इति समासान्तप्रत्ययः भवति। परन्तु समस्तपदेन प्राणिनः निर्देशः क्रियते चेत् अयं प्रत्ययः न विद्यते। यथा आकर्षः श्वा इव, आकर्षवः, आकर्षश्वः, कथम् आकर्षश्वः। अस्तु, उपमानवाची प्रयुक्तः श्वन् इत्युक्ते यत्र उपमानरूपेण श्वन् इति शब्दः प्रयुक्तः अस्ति, यस्य उत्तरपदे, तस्मात् तत्र उत्तरपदे यदि श्वन् उपमानरूपेण प्रयोगं कुर्मः, तत्समये यदि प्राणी समस्तपदे तत्समये टच् इति समासान्तप्रत्ययः विद्यते। परन्तु समस्तपदे यदि प्राणिनः निर्देशः क्रियते चेत् प्राणिनः इत्युक्ते
प्राणी उद्देश्य भवति वा तत्र पाणिनिनः इत्युक्ते प्राणिविशेषः किमपि अस्ति चेत् तदानीं न भवति इति वदति। अस्तु यथा आकर्षः श्व इव आकर्ष्वः। अस्तु भगिनि अस्तु तर्हि अग्रे इतोपि सूत्रे कानिचन सूत्राणि सन्ति तत्र विजयलक्ष्मी भगिनी पठतु। उत्तरमृगपूर्वाच्च शक्नः तत्पुरुषसमासे सक्नः तत्पुरुषसमासे पूर्वपदम् उत्तरमृगपूर्व एतेषु किञ्चन उत उपमानवाचकः शब्दः अस्ति तथा च उत्तरपदं सक्थिन् शब्दः अस्ति तस्मात् टच् इति समासान्तप्रत्ययः भवति यथा उत्तरं सक्थि उत्तरसक्थम्। उत्तरपदे तत्पुरुषसमासे पूर्वपदम् उत्तरमृगपूर्व एतेषु किञ्चन भवति अनन्तरं अथवा उपमानवाचकः शब्दः अस्ति चेत् उत्तरपदे यदि सक्थिन् इति शब्दः भवति तस्मात् टच् प्रत्ययः विधीयते उत्तरं योगः सक्थि उत्तरसक्थम् इति भवति। नावो द्विगोः यस्मिन् द्विगुसमासे नौ शब्दः कुत्र गतम् नावो द्विगोः यस्मिन् द्विगुसमासे नौ शब्दः उत्तरपदरूपेण विद्यते तस्मात् टच् इति समासान्तप्रत्ययः भवति परन्तु द्विगुसमासस्य निमित्तभूतस्य तद्धितप्रत्ययस्य यदि लुक् भवति तर्हि अयं टच् प्रत्ययः न भवति। यथा पञ्चानां नवां समाहारः पञ्चनावः। अत्र नावो द्विगोः इति सूत्रे नौ शब्दः यदि उत्तरपदरूपेण विद्यते नौ इति नावः अस्तु तस्मात् टच् इति समासान्तप्रत्ययः भवति परन्तु द्विगुसमासस्य निमित्तभूतस्य तद्धितप्रत्ययस्य यदि लुक् भवति किमर्थम् अत्र लुक् भवति भगिनी तदेव प्रक्रियायां पश्यामः इदानीम् अस्ति तदर्थमेव उक्तम् अत्र प्रत्येकं सूत्रं पश्यामः चेत् अत्र विशिष्टप्रक्रिया भवति अत्र अन्यानि सूत्राणि अपि प्रवृत्तानि भवन्ति। अत्र टच् प्रत्ययः न विधीयते अतः पञ्चानां नवां समाहारः पञ्चनावः इति भवति। अर्धाच्च पठामि किल पठतु अर्धाच्च एकनिमिष तत्र तद्धित प्रत्ययः कथम् आगच्छति पञ्च अथवा नौ तत्र तद्धित आगच्छति वा तत्रैव नौ शब्दः उत्तरपदे अस्ति चेत् तद्धितप्रत्ययः टच् प्रत्ययः आगच्छति इति उक्तं खलु तदेव तद्धितप्रत्ययः टच् एव अग्रे अर्धाच्च यस्मिन् तत्पुरुषसमासे अर्धशब्दः पूर्वपदरूपेण विद्यते तथा च नौ शब्दः उत्तरपदरूपेण विद्यते तस्मात् टच् इति समासान्तप्रत्ययः भवति यथा अर्धं नावः अर्धनावः। एतत्तु किमपि वक्तुमेव न आवश्यकम्। खार्या प्राचाम् यस्मिन् तत्पुरुषसमासे खारि शब्दः उत्तरपदरूपेण विद्यते तथा च अर्धशब्दः पूर्वपदरूपेण विद्यते उत द्विगुसमासविधानं भवति तत्र टच् इति समासान्तप्रत्ययः भवति यथा अर्धं खार्याः अर्धखारः अर्धं खार्याः इति अर्धखारः इति समस्तपदम्। द्वित्रिभ्याम् अञ्जलेः यस्मिन् द्विगुसमासे पूर्वपदं द्वि उत त्रि एतयोः किञ्चन अस्ति तथा च उत्तरपदम् अञ्जलि इति शब्दः अस्ति तस्मात्
प्राचाम् आचार्याणां मतेन टच् इति समासान्तप्रत्ययः भवति, परन्तु प्रक्रियायां द्विगुनिमित्तकस्य तद्धितप्रत्ययस्य लुक् भवति चेत् टच् प्रत्ययः न विधीयते। यथा द्वयोः अञ्जलयोः समाहारः द्वयञ्जलयः। अत्र द्वित्रि इति पूर्वपदे संख्यावाचकशब्दः भवति, उत्तरपदे अञ्जलि इति शब्दः भवति। तस्मात् प्राचाम् आचार्याणां कस्मिन् वैयाकरणस्य नाम भगिनी? प्राचाम् इत्युक्ते प्राचीन। ओ एवं वा। प्राचाम् आचार्याणां मतेन टच् इति समासान्तप्रत्ययः भवति, परन्तु प्रक्रियायां द्विगुनिमित्तकस्य तद्धितप्रत्ययस्य लुक् न भवति। तत्कारणं द्वयोः अञ्जलयोः समाहारः द्वयञ्जलः इति भवति। समीचीनम्। अनसन्तान्नपुंसकाच्छन्दसि यस्य तत्पुरुषसमासस्य उत्तरपदस्य अन्ते अन् तथा असन् इति विद्यते, तस्मात् नपुंसकरूपस्य निर्माणे वेदेषु टच् इति समासान्तप्रत्ययः भवति। एतत् वेदे एव छन्दसि। ब्रह्मणो जानपदाख्यायां यस्मिन् तत्पुरुषसमासे ब्रह्मन् शब्दः उत्तरपदरूपेण विद्यते, तथा च येन समस्तपदेन ब्रह्मण जनपदेन सह सम्बन्धः निर्दिश्यते, तस्मात् टच् इति समासान्तप्रत्ययः भवति। यथा सुराष्ट्रे ब्रह्म, सुराष्ट्र ब्रह्म। अत्र सुराष्ट्र इति कस्मिन् प्रदेशः वा? सुराष्ट्रे ब्रह्म, सुराष्ट्र ब्रह्म, तावदेव। कुमहभ्यां सुराष्ट्रः इत्युक्ते सम्यक् सम्यक्। ओ सौराष्ट्रः न तदेव प्रश्नः। सुराष्ट्र इति सम्यक् राष्ट्रः इति। सम्यक् राष्ट्रे ब्रह्म, सुराष्ट्र ब्रह्म इति समस्तपदम्। कुमहभ्याम् अन्यतरस्यां यस्मिन् तत्पुरुषसमासे कु उत महत् शब्दः पूर्वपदरूपेण विद्यते, तथा च ब्रह्मन् शब्दः उत्तरपदरूपेण विद्यते, तस्मात् विकल्पेन टच् इति समासान्तप्रत्ययः। भगिनी न द्रष्टुं शक्नोमि, किञ्चित् उपरि गच्छतु। समासान्तप्रत्ययः भवति। यथा सुराष्ट्रे ब्रह्म न कुत्र समासान्तप्रत्ययः भवति, यथा कुत्सितः ब्रह्म कुब्रह्मः। अस्तु, कुत्सितः इति विषयः तावत् भगिनि। तावत् तत्र तद्धितप्रत्ययाः सन्ति, तावान् प्रत्ययाः सन्ति तत्र। इत्युक्ते केवलं स्पेसिफिक् पदानां कृते एव खलु। प्रायेण तत्र उत्तरपदं किमपि स्यात्, पूर्वपदं किमपि स्यात् इति तादृशसन्दर्भे टच् प्रत्ययः विद्यते। किं तत्र अवधर्तव्यम् इति चेत् तत्पुरुषसमासे अपि प्रसक्तमस्ति, द्विगुसमासे अपि प्रसक्तमस्ति, कर्मधारयसमासे अपि प्रसक्तमस्ति, नै समासे अपि प्रसक्तमस्ति। तत्पुरुषः इति तत्त्वात् सर्वत्र भवति एतस्य। तर्हि कर्मधारयसमासस्य प्रसङ्गे अपि उत्तरपदम् एतेषु किञ्चन पदमस्ति चेत् तत्रापि भवितुम् अर्हति। अस्तु, एतेषां विवरणम् अग्रे दास्यामि, यतोहि तत्र बहूनि नूतनपदानि सन्ति, अपि च तत्र सूत्रस्य विवरणमपि अधिकम् अस्ति। अतः प्रक्रियां स्वीकृत्य पश्यामः। तत् प्रक्रियासन्दर्भे इतोपि नूतनसूत्राणि अपि भवन्ति, तदर्थम् अत्र किमपि न उक्तम्। इदानीम् अस्माकं 5 अधिकाराः सन्ति वा भगिनी? प्रत्ययः, परश्च, अनन्तरं प्रातिपदिक ज्ञाप् प्रातिपदिकात्, अनन्तरं समासान्तः, अनन्तरं तद्धितान्तः, सर्वे अधिकारः एव खलु? किमर्थं केवलं 5 इति वदति? तत्र अधिकारः बहवः सन्ति खलु। तत्र संहितायाम् इति अस्ति, तदपि बहूनि सन्ति, बहूनि अधिकारसूत्राणि सन्ति। अस्तु, इदानीम् अत्र समासप्रक्रियायामेव चतुर्थसोपानमस्ति समासान्तप्रत्ययः। तस्मिन् विषये एतानि सर्वाणि सूत्राणि भवन्ति तत्पुरुषप्रसङ्गे इति ज्ञातवन्तः। सूत्रविवरणम् अग्रे भविष्यति। इदानीं 5मसोपानमस्ति उत्तरपदाधिकारः इति। उत्तरपदाधिकारः इति
तदपि तत्र सामान्यम् अस्ति। यथा अस्माभिः पूर्वं चर्चितं, तत्र उत्तरपदे परे पूर्वपदस्य किमपि परिवर्तनं भवति, यथा लुक् अथवा अन्यत् किमपि भवितुम् अर्हति। तर्हि अत्र उमा भगिनी पठतु एकवारम्। पठामि। उत्तरपद अधिकारः। कुत्रचित् उत्तरपदे इति अधिकारे स्थितस्य सूत्रस्य प्रभावेण पूर्वपदे किञ्चित् कार्यं भवति। अष्टाध्याय्याम् उत्तरपदाधिकारः 631 इत्यस्मात् सूत्रात् आरभ्य 63131 इति सूत्रपर्यन्तम् अस्ति। अस्मिन् अधिकारे उत्तरपदे परे पूर्वपदस्य किञ्चित् कार्यं भवति। उत्तरपदे परे ओके। यथा विश्वमित्रः इति समासे पूर्वपदस्य स्वरस्य दीर्घत्वं भूत्वा विश्वामित्रः इति भवति। सो उत्तरपदस्य कारणेन पूर्वपदस्य किञ्चित् विकारः सम्भवति, तदेव अत्र दत्तं। कुत्रचित् उत्तरपदे इति अधिकारे पूर्वपदं पाणिनी अष्टाध्याये उत्तरपद अधिकारे यथा वर्णयति इति सूत्र विवरणं दत्तम्। पूर्वपदं किञ्चित् विश्वमित्रः इति समासे पूर्वपदस्य स्वरस्य दीर्घत्वं विश्वामित्रः भवति। सो बिकास् आफ् मित्र इति पदस्य कारणेन विश्वमित्रः विश्वामित्रः इति भवति। तत्तु आदेशः न भगिनि? आदेशः न? आदेश दीर्घत्वम् इति आदेशः एव। आदेशः एव, विकरणं नास्ति। अस्तु अस्तु। विकरणम् इत्युक्ते किम्? तदेव उक्तम् इदानीं। विकरणं न, विकारः नास्ति, आदेशः अस्ति। विकारः इति अपि वक्तुं शक्नुमः खलु। विश्व इति शब्दस्य विकारः विश्व इति अस्ति, दीर्घत्वम् इति अस्ति। विकारः एव। विकारः इति वदति चेत् आदेशः इत्येव तस्याः विवक्षा। आदेशः इति मित्रं नास्ति, सः शत्रुः, विकारः एव करोति। क्षम्यतां भगिनि, मम एकः प्रश्नः। तत्र यदि विश्वमित्रः इति वदामः, विश्वस्य मित्रः भवति, परन्तु विश्वामित्रः इत्युक्ते तत्र विश्वस्य अमित्रः इति भवति किल तत्र? न, विश्वामित्रः इत्यत्र संज्ञा अस्ति। एवं वा? विश्वामित्रः इति तत् संज्ञा खलु। परन्तु समासः कुर्मः तो विश्वस्य अमित्रः। तत्र सन्दर्भः कः इति द्रष्टव्यम्। विश्वस्य अमित्रः इति वक्तुम् इच्छति चेत् तदानीं तादृशं भवितुम् अर्हति, परन्तु तत्र सन्दर्भः कः इति द्रष्टव्यम्। सन्दर्भं दृष्ट्वा एव तत्र अर्थस्य निर्णयः भवति खलु। अतः तत्र सन्दर्भः तादृशम् अस्ति वा इति द्रष्टव्यम्। अस्तु, इदानीं तत्र सरला भगिनी सूत्रम् अग्रे पठतु। सरला भगिनी। भगिनी नास्ति वा? अस्तु, अरविन्द महोदय पठतु। सामान्य तत्पुरुषसमासः नै प्रभृतयः कर्मधारयसमासः द्विगुसमासः चेति। प्रथमं सामान्य तत्पुरुषसमासाः। द्वितीय तत्पुरुषात् आरभ्य सप्तमी तत्पुरुष पर्यन्तं तत्सम्बन्धसूत्राणि अग्रे विवृतानि। अष्टमाध्याय्यां प्रथम तत्पुरुष सूत्रसमासस्य कृते सूत्रं न उक्तम्। प्रथम तत्पुरुषः इत्यस्य एकदेशी समासः इति व्यवहारः अस्ति व्याकरणे। अयम् एकदेशी समासः षष्ठी तत्पुरुष समासस्य अपवादः अस्ति। तत्र तत्पुरुषसमासस्य विषये द्वितीय तत्पुरुष इति द्वितीय विभक्ति आरभ्य सप्तमी विभक्तिपर्यन्तं सम्बन्धसूत्राणि तत्पुरुषसम्बन्धानि सूत्राणि वर्तते अग्रे।
अष्टमी प्रथमाविभक्त्यां तत्पुरुषसमासस्य पृथक् सूत्रं न दत्तमस्ति। एकदेशी समासः इति व्यवहारे अस्ति, तस्य एव प्रथमा तत्पुरुष इति वक्तुं शक्यते, यतोहि तत् एकदेशी षष्ठी तत्पुरुषस्य अपवादः अस्ति। तत्कारणेन एकक्षणं महोदय, इति इदानीं सामान्यतत्पुरुषसमासः इति विषयः अस्माकं पुरतः अस्ति। तर्हि सामान्यतत्पुरुषसमासस्य प्रसङ्गे अस्माभिः किं ज्ञातं गतवर्गे इति चेत्, तत्र सामान्यतत्पुरुषसमासे द्वितीया तत्पुरुषसमासः, चतुर्थी तत्पुरुषसमासः, पञ्चमी तत्पुरुषसमासः, सप्तमी तत्पुरुषसमासः, अनन्तरं षष्ठी तत्पुरुषसमासः। सप्तमी इत्यस्य अनन्तरं षष्ठी तत्पुरुषसमासः इति सूत्राणि तथा सन्ति, तादृशक्रमेण सूत्राणि सन्ति। अत्र प्रथमा तत्पुरुषसमासः इति व्यवहारः नास्ति पाणिनीयव्याकरणे। यद्यपि लोके पुस्तकेषु पश्यामः, तस्य एव एकदेशी समासः इति अस्ति। एकदेशी समासः इति वस्तुतः षष्ठी तत्पुरुषसमासस्य अपवादः अस्ति। एकदेशी समासः कथं भवति इति अग्रे पश्यामः। इदानीं द्वितीया तत्पुरुषसमासः इति सूत्रं, प्रथमं सूत्रमस्ति। महोदय पठतु। द्वितीया तत्पुरुषसमासः भवति। एकः संशयः अस्ति, सम्बद्ध and सम्बन्ध द्वयोः भेदः कः? अत्र सम्बद्धसूत्राणि इति दृश्यते। कुत्रचित् सम्बन्ध इति अस्ति, तयोः अर्थं न सम्बन्धः इत्युक्ते रिलेशन् इत्यर्थः। कयोः सम्बन्धः? सम्बन्धः इत्युक्ते रिलेशन्, पदार्थद्वयमस्ति, तयोः मध्ये सम्बन्धः, अवयव अवयवी भावः सम्बन्धः अस्ति, अनयोः मध्ये सम्बन्धः अस्ति। अथवा किं वदामः तत्र सामान्यविशेष सम्बन्धः, सामान्यं किमपि अस्ति, विशेष किमपि अस्ति, तयोः मध्ये सम्बन्धः इति वदामः, रिलेशन् इति वदामः। सम्बद्ध इत्युक्ते रिलेटेड्। सम्बद्धसूत्रम् इत्युक्ते तस्य विशेषे, तत्र तस्मिन् विषये तत् सम्बद्ध इत्युक्ते रिलेटेड् सूत्राणि इति भेदः। अवगतं वा? धन्यवादः भगिनी। द्वितीय तत्पुरुषसमासस्य विषये षट् सूत्राणि सन्ति। द्वितीय अध्यायस्य प्रथमपादस्य चतुर्विंशतिसूत्रात् आरभ्य 29 पर्यन्तम् अस्ति। क्रमेण एतेषां सूत्राणां विषये पठिष्यामः। प्रथमं द्वितीयान्तस्य सुबन्तस्य श्रित अतीत पतित गत अत्यस्त प्राप्त आपन्नैश्च एतैः पदैः सह द्वितीया तत्पुरुषसमासः भवति। सूत्रमस्ति द्वितीया श्रित अतीत पतित गत अत्यस्त प्राप्त आपन्नैः इति। द्वितीयान्तं सुबन्तं श्रित अतीत पतित गत अत्यस्त प्राप्त आपन्न इत्येतैः सुबन्तैः सह समस्यते। द्वितीयान्तं सुबन्तं श्रितादिभिः सह समस्यते। तत्पुरुषसमासश्च समासो भवति। श्रितश्च अतीतश्च पतितश्च गतश्च अत्यस्तश्च प्राप्तश्च आपन्नश्च तेषाम् इतरेतरद्वन्द्वः श्रितातीत पतित गत अत्यस्त प्राप्त आपन्नैः आपन्नास्तैः। प्रत्यग्रहणे तदन्तग्राह्यः परिभाषा तदन्तविधिः भवति। तेन बलेन तदन्तविधिः भूत्वा द्वितीयान्तः इति अर्थः लभ्यते। द्वितीया प्रथमान्तं श्रित अतीत पतित गत अत्यस्त प्राप्त आपन्ने। तृतीयान्तं द्विपदमिदं सूत्रं सुभामन्त्रिते पराङ्गवत् स्वरे इत्यस्मात् सूत्रात् सुप् इत्यस्य अनुवृत्ति भवति। सह सुपा इत्यस्मात् सूत्रात् सुपा इत्यस्य अनुवृत्ति भवति। अत्र सुपा इति शब्दस्य वचनपरिणामः इति
परिमाणः इति कृत्वा बहुवचने भवति। प्राक् कडार समासः इत्यस्य अधिकारः अस्ति, तत्पुरुषः इत्यस्य अधिकारः, विभाषा इत्यस्य अधिकारः, अनुवृत्तिसहितसूत्रं, द्वितीया सुप् श्रित अतित पतित गत अत्यस्त प्राप्त आपन्नैः सुब्भिः सह विभाषा तत्पुरुष समासः। प्रथम द्वितीया सामान्य तत्पुरुष सूत्रस्य द्वितीया तत्पुरुष समासस्य सूत्रमस्ति द्वितीया श्रित अतित तत्पतित गत अत्यस्त प्राप्त आपन्नैः इति। तत्र उत्तरपदं श्रित अतित पतित गत अत्यस्त प्राप्त आपन्न एतयोः एकं पदम् उत्तरपदं भवति कृत्वा तस्य पूर्वं सुबन्धं द्वितीया विभक्तिं भवति इति कृत्वा द्वितीया तत्पुरुष समासं भवति एतयोः पदयोः समसनं कृत्वा। समीचीनम्। अत्र पश्यन्तु, अत्र सूत्रमस्ति द्वितीया श्रितातीत पतित गत्यस्त प्राप्तापन्नैः इति अस्ति सूत्रं। तर्हि अत्र प्रथमं पदमस्ति द्वितीया इति पदमस्ति। द्वितीया इति पदस्य विभक्तिः का? एकवचनं। तृतीया खलु भगिनि? प्रथमविभक्ति। द्वितीया इति पदस्य प्रथमाविभक्तिः। श्रितातीतपतित इत्यस्य पन्नैः तृतीया विभक्ति बहुवचनं। तृतीया बहुवचनमस्ति। तर्हि अत्र एतावता यद् अस्माभिः पठितं तत् आधारीकृत्य अत्र समासे किं पदं पूर्वं भवति? किं पदं पूर्वं भवति? द्वितीयान्तं पदं। द्वितीयान्तं पदं पूर्वं भवति। उत्तरपदं किं भवति? इति आगच्छति। प्रथमविभक्ति एकवचनं वा भगिनि? मम प्रश्नः कः भवति? किं पृच्छति? पुनः पृच्छतु। प्रथमशब्दस्य कृते तत्र कृष्णम् इति भवति चेत् कृष्णाश्रितः इति अस्ति चेत् तत्र प्रथमशब्दं द्वितीयविभक्ति एकवचनम् एव अस्ति। न, मम प्रश्नः भिन्नः। भवति अन्यत् किमपि उदाहरणं स्वीकृत्य वदति। मम प्रश्नः सूत्रं दृष्ट्वा किं पदं पूर्वं भवति इति मम प्रश्नः। भवती वदतु, किं पदं पूर्वमस्ति? सूत्रं दृष्ट्वा द्वितीया श्रितातीतपतित गत्यस्त प्राप्तापन्नैः इति सूत्रं दृष्ट्वा किं पदं पूर्वमस्ति इति भवती वदतु। किं पदम् अस्ति तत्र? तत्र नियमः कः? श्रित न, अत्र केवलं विजया भगिनी वदति। अत्र कः नियमः अस्ति? वदतु भगिनि। किमपि नूतनं नास्ति तत्र। कथं जानीमः किम्? अस्तु भगिनि। तत्र श्रित एव अस्ति खलु प्रथमशब्दः। मम प्रश्नः अस्ति, सूत्रं दृष्ट्वा कथं जानीमः किं पदं पूर्वमस्ति इति प्रश्नः। अत्र मेहुल् महोदय साहाय्यं करोतु। अस्तु भगिनि। अत्र विभक्त्यन्तम् अत्र समासप्रक्रियायाः कृते समासविधिसूत्रमस्ति द्वितीया श्रितातीतपतित गत्यस्त प्राप्तापन्नैः। एतस्मिन् सूत्रे द्वितीया इति पदं प्रथमाविभक्त्यां निर्दिष्टमस्ति। अतः वयं दृष्टवन्तः अव्ययभावसमासस्य कृते अपि प्रथमानिर्दिष्टं यत् पदम् अस्ति समासविधानसूत्रे यत् पदं प्रथमानिर्दिष्टमस्ति तस्य उपसर्जनसंज्ञा भवति। अपि च उपसर्जनं पूर्वम् इत्यनेन तस्य शब्दस्य पूर्वनिपातः इत्युक्ते पूर्वपदं तत् पदं भवति इति वयं पठितवन्तः। अतः अत्रापि एतस्मिन् सूत्रे द्वितीया इति पदं प्रथमविभक्त्यां निर्दिष्टम् अस्ति। अतः द्वितीयान्त यत् सुबन्तपदम् अस्ति स एव पदं
उपसर्जनसंज्ञा प्राप्नोति अतः तस्य एव पूर्वनिपातः भवति। समीचीनं। विजयभगिनी वदतु, किम् अवगतम्? तत्र द्वितीय इति पदम् अस्ति, एतत् प्रथम एकवचनमेव अस्ति। उपसर्जनं प्रथमम् आगच्छति चेत् तत्र पूर्वनिपातः भवति, अतः तत्र उपसर्जनं संज्ञा भवति। किमर्थं द्वितीय इत्यस्य उपसर्जनसंज्ञा? एतत् पूर्वनिपातः इति भवति, अतः तत्र उपसर्जनसंज्ञा इति भवति। न न न, केन सूत्रेण उपसर्जनसंज्ञा? महोदय इदानीम् उक्तं खलु, प्रथमानिर्दिष्टं समास उपसर्जनम् इति सूत्रेण। आं भगिनि। पूर्वनिपातः केन सूत्रेण? पूर्वनिपातः उपसर्जनं पूर्वम् इति पूर्वनिपातः। तर्हि इदानीं तत्र द्वितीयान्तं पदं पूर्वं भवति। किमर्थं भवति? यतोहि द्वितीया इति पदं सूत्रे प्रथमाविभक्तौ अस्ति। अस्तु, तर्हि इदानीं द्वितीया इति एव उक्तमस्ति। तर्हि सूत्रे द्वितीया इति उक्तमस्ति। द्वितीया इत्यस्य कः अर्थः? सामान्यतया द्वितीया इति वदामः चेत् कः अर्थः व्याकरणे? द्वितीया विभक्ति इति अर्थः। द्वितीया इत्यनेन द्वितीया विभक्तिः इति अर्थः। परन्तु तत्र द्वितीया विभक्तिः इति वयं पश्यामः चेत् तत्र विभक्तिप्रत्ययस्य श्रितातीतपतित इत्यनेन सह समासः वा इति चेत् न सङ्गच्छते खलु। द्वितीया विभक्तिः श्रितातीतपतित इत्यनेन सह समासः इति न सङ्गच्छते। अतः द्वितीया इति यदा वदामः प्रत्ययग्रहणे, द्वितीया इत्युक्ते प्रत्ययः अस्ति, द्वितीया विभक्तिप्रत्ययः। तर्हि द्वितीया विभक्तिप्रत्ययः यस्य अन्ते अस्ति, तर्हि तत्र परिभाषा का इति चेत् प्रत्ययग्रहणे तदन्ताग्राह्याः इति अस्ति। तर्हि यत्र प्रत्ययस्य उल्लेखः अस्ति सूत्रे तत्र तदन्तस्य ग्रहणं भवति, इत्युक्ते यस्य अन्ते तादृशप्रत्ययः अस्ति। अतः अत्र द्वितीया इति विभक्तिप्रत्ययः इति चेत् प्रत्ययग्रहणे तदन्ताग्राह्याः इति परिभाषया द्वितीयान्तं पदम् इति अर्थः। द्वितीया विभक्तिः यस्य अन्ते अस्ति, कस्य अन्ते भवति? पदस्य अन्ते भवति। सुप्रत्ययः प्रातिपदिकात् विधीयते, तस्य पदत्वं भवति। अतः द्वितीयान्तं पदम् इति अर्थः लभ्यते। अतः द्वितीयान्तं पदं केन सह समस्यते इति चेत् उत्तरपदं श्रुत, अतीत, पतित, गत, अत्यस्त, प्राप्त, आपन्नः इत्येतेषु कश्चन शब्दः अस्ति चेत् तदानीं तत्पुरुषसमासः भवति, विकल्पेन भवति इति सूत्रार्थः। अस्तु, इदानीं समयः अपि अतीतः। कोऽपि प्रश्नः अस्ति वा? भगिनी, केवलं तत्र द्वितीया विभक्ति एकवचनं द्विवचनं अथवा बहुवचनं भवति चेदपि एतत् सूत्रं कार्यं करोति खलु? वचनं किमपि अस्ति चेदपि कृष्णा द्वितीया इत्युक्ते द्वितीया विभक्ति एकवचने द्विवचने बहुवचने अस्ति चेदपि सूत्रं कार्यं भवति वा इति प्रश्नः खलु? उदाहरणमस्ति वा? कृष्णान् श्रितः इति भवति वा? कृष्णान् श्रुतः इति, कृष्णान् श्रुतः इति अस्ति चेदपि कृष्णश्रुतः इत्येव भवति खलु? द्वितीयान्तम् एव पदमस्ति, तत्र विभक्तिलोपः भवति, कृष्णश्रुतः इत्येव समस्तपदम्। प्रथमाविभक्तौ भवतु, द्वितीयाविभक्तौ भवतु, एकवचने भवतु, बहुवचने भवतु, यत्किमपि भवतु। प्रातिपदिकं स्वीकुर्मः किल भगिनी? प्रातिपदिकमेव स्वीकुर्मः, कृष्ण इति स्वीकुर्मः। अतः तत्र वचनं यत्किमपि भवतु। अतः इति सूत्रमस्ति, प्रथमं सूत्रम्। अत्र पुनः एकवारं पठन्तु सर्वे, इतः अग्रे सर्तुं शक्नुमः। अत्र अग्रे उदाहरणानि सन्ति, तत्सर्वं पठित्वा अग्रे सर्तुं शक्नुमः। अत्र सरलमेव, किमपि नास्ति। अत्र तत्पुरुषसमासस्य प्रसङ्गे किं स्मर्तव्यम् इति चेत् सर्वदा उत्तरपदं सूत्रेषु एव उच्यते। सामान्यतया केवलं षष्ठीतत्पुरुषसमासे एव उत्तरपदं किम् इति न उक्तं। पूर्वपदं षष्ट्यन्तम्, उत्तरपदं यत्किमपि भवितुमर्हति। परन्तु अन्यत्र सर्वत्र उत्तरपदं किम् इति सूत्रे एव उच्यते। अतः पूर्वपदं किम् इत्यपि इत्युक्ते पूर्वपदं द्वितीयान्तं पदं तृतीयान्तं पदम् इति जानीमः, उत्तरपदं किम् इति सूत्रेषु उच्यते। तदाधारीकृत्य एव समासः भवति। इत्युक्ते वयं तु अन्यत् किमपि नूतनं पदं संस्थाप्य तत्र समासं कर्तुं न अर्हामः।
सर्वं दत्तं सर्वं दत्तं तावदेव वयं कर्तुं शक्नुमः अन्यत् किमपि धन्यवादः नमस्कारः धन्यवादः